मे कल्याणं वैभोगमे लक्ष्मी कल्याणं वैभोगमे क्षीरोधार्णवसम्बोध यत्रिनेत्रिसमुद्भवा गृहणाख्यं मया दत्तं रोहिण्या सहिता श्रुतिं ससिन्हे ज्योत्स्नास्पदे नमस्तुभ्यं नमस्ते ज्योतिषाम्बदे नमस्ते रोगिणीकान्त सुधाकुम्भनमोऽस्तु ते कृष्णाय इदमर्घ्यम् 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 जातकंसवधार्ताय भूभारोत्तरणाय च दानवानां विनाशाय दैत्यानां निधनाय च पाण्डवानां हितार्थाय धर्मसंस्थापनाय च यादवानां च रक्षार्थं वसुधैवकुलोत्पवा गृहणाख्यं मया दत्तं देवक्या सहितो हरे चंद्राय इदमर्घ्यम् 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 हि जप्तजातवेदोऽथपक्नं निरुद्धि मम पशोगं समज्ञमावगजीवनन्तदिशोः दशाह्वं ऋग्वाम् अग्निमेदे पुरोगितं यज्ञस्य धेम मृत्युजम् ओदाहरं रत्नजातमं ऋग्वाम् चतुर्येत्वा भाग्यवत्सवभाग्यवत्सदेवो वत्सविदा प्रार्पयत् श्रेष्ठतमाय कर्मणे ऋग्वाम् अग्नायाय वेदहे गृणानो हव्यदादये निगोदा सत्यपरिगिषे ऋग्वाम् सन्नो देवीरविट्टय आवो भवन्ति वीदयेः सह्योरविस्त्रबन्धुनः ऋग्वाम् ओमित्यग्रे व्याघ्रेत् नमहिति पश्चात् नारायणायति पृष्ठात् ओमित्येकाक्षरं नमहिति द्व्यक्षरे नारायणायेति पञ्चाक्षराणि ये दत्रै नारायणस्याष्टाक्षरं पदम्